हृदयसरसिजं दीप्तमुद्यत्प्रकाशं सत्यं शान्तस्वरूपं सकलमुनिवनपद्मषण्डैकवेद्यं जाग्रत्स्वप्ने सुषुप्तौ त्रिगुणविरहितं शङ्करं न स्मरामि क्षन्तव्यो मे पराध शिव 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 भोः श्रीमहादेव शम्भो चन्द्रोद्भासितशेखरे स्मर हरे गंगाधरे शंकरे सर्पैर्भूषितकण्ठकर्णविवरे नेत्रोक्थवैश्वानरे दन्तित्वत्कृतसुन्दराम्बरधरे त्रैलोक्यसारे हरे मोक्षाब्दं गुरुचित्तवृत्तिमुखममलाम् अन्यैस्तु किं कर्मभिः किं यानेन धनेन वाजिगरिभिः प्राप्तेन राज्येन किं वा पुत्रकलत्रमित्रपशुभिः देहेन देगेन किं ज्ञात्वा एतत्क्षणभङ्गुरं सपतिरे त्याज्यं मनो दूरतः स्वात्मार्थं गुरुवाक्यतो भज भज श्रीपार्वती वल्लभम् पौरोहित्यं व्रजनिजरितं ग्रामणित्वं नियोगो माढापत्यं ह्यमृतवचनं साक्षिवादपरान्नं ब्रह्मद्वेषखलजनरतिप्राणिनां निर्दयत्वं मा भूदेव मम पशुपते जन्मजन्मान्तरेषु आयुर्नश्यति पश्यतां प्रतिदिनं याति क्षयं यौवनं प्रत्यायान्ति गताः पुनर्न दिवसाः कालो जगद्भक्षकः लक्ष्मीस्तोयतरङ्गभङ्गजपला विद्युच्चलं जीवितं तस्मान्मां शरणागतं करुणया त्वं रक्ष रक्षाधुना सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि जवाबानि जन्मान्तरकृतानि जातानि तानि पुनश्चन्ति प्रदक्षिणवदेते पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां कृपया देवशरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं तस्मात् कारुण्यभावेन रक्ष रक्ष जनमहेश्वर उपचारापदेशेन कृतारहरहर्मया अपचाराणि मां सर्वान् क्षमस्व परमेश्वर मंत्रहीनं चपण मंत्रहीनं क्रियाहीनं भक्तिहीनं महेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे कायेन वाचा मनसा इन्द्रियैर्वा बुद्ध्या आत्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणाय इति समर्पयामि। ఒకసారి సాష్టాంగ నమస్కారం